सत्यं परं ब्रह्म। रूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। गुणरूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। गुणरूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। रूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। रूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। रूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। रूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। रूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। रूपं न च शब्दरूपं न गन्धो न रसः परेऽस्मिन् न श्वास न च भोजनं तस्य नित्यशुद्धनिरञ्जनदेवः। ॐ निराकाराय नमः। ॐ निरञ्जनाय नमः। ॐ वेदस्वरूपाय नमः। ॐ एकं सत्यं परं ब्रह्म। ॐ निराकाराय नमः। ॐ निरञ्जनाय नमः। ॐ वेदस्वरूपाय नमः। ॐ एकं सत्यं परं ब्रह्म। ॐ निराकाराय नमः। ॐ निरञ्जनाय नमः। ॐ वेदस्वरूपाय नमः। ॐ एकं सत्यं परं ब्रह्म। ॐ निराकाराय नमः। ॐ निरञ्जनाय नमः। ॐ वेदस्वरूपाय नमः। ॐ एकं सत्यं परं ब्रह्म। एको देव सर्वभूतेषु गूढः। अजो नित्य शाश्वतूर्यं पुराणः। तजस्मिन् प्रीतं